सचिता नंद सद्गुरु साईनाथ महाराज की जय दे, दे पंचारते करो बाबा से आरते करो साहेब से आरते करो बाबा आरते उठा उठा हो बांधव ओवाळो हार मा

श्रुतिव्यता अगाध तव करणी मार्गधा विषे अनाता धाविषे अनाता आरति साये मा कलियो मे अवतार सगुड पर ब्रह्म साचार अवतीर्ण स्वामी दत्त दृगम्बर दत्त दृगम्बर आरति राय पाठा दिवसा गुरुवाे भक्त करे देवारि प्रभु पद भावया प या तुवा तक निर्मल तोया निज सुख पाला वे माधवाया सम्भरा भाक आपोले भाक आरती साई बाबा सौख्यदाता दत्ता अवधूताधूताव चरणी देवी तो माता जय देव जय देवा अवतरसे नाही तो दा विसी निज भजनी दा विसी नाला संख्य रूपा हर से दे तो संकट दिलजनी तो जय दे जय देव दत्ता भवधूतायि अवधूता जोडु करतव चरणीवि को माता जय देव जय देवा दत्वरुपी दर्शन त्वादिभे संशयनिरसुयार्तन वैता गालविने गोपि चन्दा मन्दा त्वार्ते उद्धरिले कोमिरवंशीरन् कुनि लोका तार्ये जय देव दत्ता अवधूता उवधूता शोणी कर तव चरणी देवी तो माता जय देव जय देवा वेदन तत्त्वे हिन्दु प्रवदातायी दावायासि धादा पुनरपि नर देहि तादृश देवाने जय देव जय देव दत्ता अवधूतायि अवधूता तव चरणी भेरी गोमाता जय देव जय देवा देवातायि माता त्वत्परलत भावे परमाया मोहित जन जल जरिवावे तत्पय सकलांते संकट निरसावे ते शिवरिदे त्वज कृष्णा ने गावे जय देव जय देव दत्तावधूता साई अवधूता चोरि कर तव चरणी देवी तो माता जय देव जय देव चिरणी माधे मंडरपुरा बाबा रमावरा शुद्ध भक्ति चन्द्र बागा कदागा कदा कदागा भाव भावण्डाली कदागा याहो याहो वेद कु बाबा सिवद्रा सेभद्रु बाबा सिव कु भे बाबा साये

य कं राम राम हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्री गुरुदेवा दत्त हरि ओम् जन्मेन जय जन्त देवा सारि भरमाणि प्रमान्यासन्न ते ह महिमान स जन्त पूर्वे साध्या सन्ति देवाः ओम् राजाधिराजाय साहिने नमो भयम् वै श्रवणाय कुर्महे समे कामान कामकामाय मय्या कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यम् भोजम् स्वाराज्यं वैराज्यं पार्वे श्यम राज्यं महारा जमाधिपत्यमयं समन्तवर्याः हि स्यात् सार्वभौम सार्वशान्ता परार्धात् पृथिवै समुद्रपर्यन्ताय हे कराळिति देश च लोको विगेतो मर्तः परिवेष्टारो मरुतस्यावसङ्गृहे आवीक्षितस्य का पप्रे विश्वे देवा सभा श्रीनारायण वासुदेवा य स चिदानन्द सत्पुरो साइनाथ महाराजगे अनन्ता तुलाते कसे रे स्तभाे अनन्ता तुला ते कसे रे नमावे भावे अनन्ता मुकासा शिनेशे श गाता नमस्तार साष्टाङ्गीसायि नाता स्मरावे मणित्व भावे पुरावे तरि पाठे स्वभावे तरावे जगातारुणीमायता नमस्कार साष्टाद श्री दाता सा वसेदो सदाता भया सन्त लीला विषयाद्रलोका परिदो जनाला परीयान्तरिदैवल्यदाता नमस्कार साष्टा यश्री साई धाता करालाधराज वाचा तरा सार्थका साध दे भोत नमस्कार साष्टाङ्गी सायि नाता सुरादेकजा पदावन् विधाते शुकादेकजान्ते समानात्व प्रयादिर्ते पदे प्रभोता नमस्कार नमस्कार साष्टाद श्रीसारि दाताय दिगम्बरा अक्षय नृपावतारा तर वहि व्यापकतो चुपितारा

करे, दिनर जने रक्षिसिस अंकट वारुदि सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सं नमस्तान संहारयितुं स्वभक्ते छयामृशं दर्शयन्तं न मामेश्वरं सद्गुरुं साहि दातम् ीड्यं फलो वा गतिकं पुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणत्वा न मामेश्वरं स गुरुं सायिनाकम् त्वम्बोधिमगनार्जिताना जनानां स्वबाश्रितानां स्वभक्ते प्रियाणां स्वमुद्धारणार्थं कलौ सम्भवन्तम् नमामीश्वरं स गुरुं सायिनाथं सदाभिं ववृक्षस्य मूलाभिवासा सुधास्राभिणं ते तमव्याप्रियन्तं तरु कल्पवृक्षाधिकं साधयन्तं नमामेश्वरं स गुरुं सायिनाथं सदा कल्पवृक्षस्य तस्याभिमूले भवद्भावभुद्यात् सवर्यादिसेवा दृढा पूर्वता मुक्तिमुक्ते प्रदन्तं नमामेश्वरं गुरुं सायिनाथम् अनेका श्रुतातरज्ञराविदासे समावेशृतेषा नमास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामेश्वरं सद्गुरुं सायिदातम् ताम्रे श्रमा राममेवाभिरामम् सदा सज्जनय सन्न मध्ये जलाबोदं वादरा प्रदन्तम् नमामेश्वरं स सायि नाम अजन्माध्यमेकं परं राम्ब साक्षात् स्वयं सं भव राममेवावतीर्णम् भवन्द ਵਾ ਬੀਸ਼ਵਰੰ ਸਰ ਗੁਰੂ ਸਾਹਿਬਾਨ ਸਰ ਸ੍ਰੀ ਸਾਹਿਬਾਏ ਸ਼ਰਪਾ ਨਿ ਦੇਖਿ ਲਨੁਰਾ सर्वार्थसिद्धप्रद प्रद युष्मत्पादरज प्रभावमतुलम् धातापि वक्ता क्षमः सदभक्त्या शरणम् कृताञ्जलि पुट सम्प्रापितोऽस्मि प्रभो मम राघवोत्तम भक्त काम विबुध द्रुमम् प्रभो माययोपहत चित्त शुद्धैः चिन्तयाम्यः हरणि शङ्कुरा शरत् प्रतिमम् प्रकाश कृपादपात्रम् तव सायिनात स्वदीयपाब्ज समाश्रिताना स्वच्छाययातापमपाकरोतु उपासनादैवत सायिनाथ स्तमैर्वयोपास निवेर्मनो मे तव पात्रयोर्मे गृह्वा यथाब्जे मकरन्त लुब्धा अनेकजन्मार्जित भवेद् भवत्पाद सरोज दर्शनात् क्षमस्व सर्वान पराधपुञ्जकान् प्रसीद साये सद्गुरोदया श्री चरणां प्रबोत चित्ता तत्पाद सेव नरता भक्त्या संसारजन्यदुरितो धनिर्गतास्ते कैवल्य धाम परमम् समवाप्नुवन्ते श्रोत्रमेतत्पठे भक्त्या यो नरः सदा सद्गुरो साइनाथस्य कृपा भवे ध्रुवम् कृतं वा कायजौ कर्मजौ वा श्रवण वा मानसं वा परादम् वा सर्वमे तत्क्षमस्व जय जय करुणाब्धे श्री प्रभो साई श्री सचिदानन्द सद्गुरो साईनाथ महाराज के जय YEAH! yeah.